अथ त्रयोविंशत्यधिकशततमः सर्गः। अनुज्ञातं तु रामेण तद्विमानमनुत्तमं हंसयुक्तं महानादमुत्पपात विहायसं। पातयित्वा ततश्चक्षुः सर्वतो रघुनन्दनः अब्रवीन्मैथिलीं सीताम् रामः शशिनिभाननाम्। कैलाशशिखराकारे त्रिकूटशिखरे स्थिताम् लङ्कामीक्षस्व वैदेहि निर्मिताम् विश्वकर्मणा। एतदायोधनं पश्य मांसशोणितकर्दमम् हरीणाम् राक्षसानाम् च सीते विशशनम् महत्। एष दत्तवरः शेते प्रमाथी राक्षसेश्वरः तव हेतोर्विशालाक्षि निहतो रावणो मया। कुम्भकर्णोऽत्र निहतः प्रहस्तश्च निशाचरः धूम्राक्षश्चात्र निहतो वानरेण हनूमता। विद्युन्माली हतश्चात्र शुषेणेन महात्मना लक्ष्मणेनेन्द्रजिच्चात्र रावणिर्निहतो रणे। अङ्गदेनात्र निहतो विकटो नाम राक्षसः विरूपाक्षश्च दुष्प्रेक्षो महापार्श्वमहोदरौ। अकम्पनश्च निहतो बलिनोऽन्ये च राक्षसाः ऋषिराश्चातिकायश्च देवान्तकनरान्तकौ। युद्धोन्मत्तश्च मत्तश्च राक्षसप्रवराबुभौ निकुम्भश्चैव कुम्भश्च कुम्भकर्णात्मजौ बली। वज्रदंष्ट्रश्च दंष्ट्रश्च बहवो राक्षसा हताः मकराक्षश्च दुर्धर्षो मया युधि निपातितः। अकम्पनश्च निहतः शोणिताक्षश्च वीर्यवान् यूपाक्षश्च प्रजङ्घश्च निहतौ तु महाहवे। विद्युज्जुह्होऽत्र निहतो राक्षसो भीमदर्शनः यज्ञशत्रुश्च निहतः सुप्तघ्नश्च महाबलः। सूर्यशत्रुश्च निहतो ब्रह्मशत्रुस्तथा परः अत्र मन्दोदरी नाम भार्या तं पर्यदेवयत्। सपत्नीनां सहस्रेण साग्रेण परिवारिता एतत्तु दृश्यते तीर्थं समुद्रस्योपरानने। यत्र सागरमुत्तीर्य तां रात्रिमुषिता वयम् एष सेतुर्मया बद्धः सागरे लवणार्णवे। तव हेतोर्विशालाक्षि नलसेतुः सुदुष्करः पश्य सागरमक्षोभ्यं वैदेहि वरुणालयम्। अपारमिव गर्जन्तं शङ्खशुक्तिसमाकुलं हिरण्यनाभं शैलेन्द्रं काञ्चनं पश्य मैथिली। विश्रमार्थं हनुमतो भित्त्वा सागरमुत्थितम् एतत् कुक्षौ समुद्रस्य स्कन्धावारनिवेशनम्। अत्र पूर्वं महादेवः प्रसादमकरोद्विभुः एतत्तु दृश्यते तीर्थं सागरस्य महात्मनः। सेतुबन्ध इति ख्यातं त्रैलोक्येन च पूजितम् एतत् पवित्रं परमं महापातकनाशनम्। अत्र राक्षसराजोय माजगाम विभीषणः
एषा सा दृश्यते सीते किष्किन्धा चित्रकानना सुग्रीवस्य पुरी रम्या यत्र बाली मया हतः अथ दृष्ट्वा पुरीं सीता किष्किन्धां बालिपालिताम् अब्रवीत् प्रश्रितं वाक्यं रामं प्रणयसाध्वजा सुग्रीवप्रियभार्याभिस्तारा प्रमुखतो नृप अन्येषां वानरेन्द्राणां स्त्रीभिः परिवृतायं गन्तुमिच्छे सहायोध्यां राजधानीं त्वया सह एवमुक्तोऽथ वैदेह्या राघवः प्रत्युवाच ताम् एवमस्त्विति किष्किन्धां प्राप्य संस्थाप्य राघवः विमानं प्रेक्ष्य सुग्रीवं वाक्यमेतदुवाचः ब्रूहि वानरशार्दूल सर्वान् वानरपुङ्गवान् स्त्रीभिः परिवृताः सर्वे ययोध्यां यान्तु सीतया यथा त्वमपि सर्वाभिः स्त्रीभिः सह महाबल अभित्वरय सुग्रीव गच्छामः प्लवगाधिप एवमुक्तस्तु सुग्रीवो रामेणामित तेजसा वानराधिपति श्रीमांस्तैश्च सर्वैः समावृतः प्रविश्यान्तः पुरं शीघ्रं तारामुद्वीक्ष्य सोऽब्रवीत् प्रिये त्वं सह नारीभिर्वानराणां महात्मनां राघवेणाभ्यनुज्ञाता मैथिली प्रियकाम्यया त्वरत्वमभिगच्छामो गृह्यवानरयोषितः अयोध्यां दर्शयिष्यामः सर्वा दशरथस्त्रियः सुग्रीवस्य वचः श्रुत्वा तारा सर्वाङ्गशोभना आहूय चाब्रवीत् सर्वा वानराणां तु योषितः सुग्रीवेणाभ्यनुज्ञाता गन्तुं सर्वैश्च वानरैः मम चापि प्रियं कार्य मयोध्यादर्शनेन च प्रवेशं चैव रामस्य पौरजानपदैः सह विभूतिं चैव सर्वासां स्त्रीणां दशरथस्य च तारया चाभ्यनुज्ञाताः सर्वा वानरयोषितः नेपथ्यविधिपूर्वं तु कृत्वा चापि प्रदक्षिणम् अध्यारोहन् विमानं तत् सीतादर्शनकाङ्क्षया ताभिः सहोत्थितं शीघ्रं विमानं प्रेक्ष्य राघवः ऋष्यमूकसमीपे तु वैदेहीं पुनरब्रवीत् दृश्यते सौ महान् सीते सविद्युदिवतो यदः ऋष्यमूको गिरिवरः काञ्चनैर्धातुभिर्वृतः अत्राहं वानरेन्द्रेण सुग्रीवेण समागतः समयश्च कृतः सीते बधार्थं बालिनो मया एषा सा दृश्यते पम्पा नलिनी चित्रकानना त्वया विहीनो यत्राहं विललापसुदुःखितः अस्यास्तीरे मया दृष्टा शबरी धर्मचारिणी अत्र योजनबाहुश्च कबन्धो निहतो मया दृश्यते सौ जनस्थाने श्रीमान् सीते वनस्पतिः जटायुश्च महातेजा स्तवहेतोर्विलासिनी रावणेन हतो यत्र
पक्षिणां प्रवरो बली। हरश्च निहतो यत्र दूषणश्च निपातितः त्रिशिराश्च महावीर्यो मया बाणैरजिह्मगैः। एतत्तदाश्रमपदमस्माकं वरवर्णिनि पर्णशाला तथा चित्रा दृश्यते शुभदर्शने। यत्र त्वं राक्षसेन्द्रेण रावणेन हृता बलात् एषा गोदावरी रम्या प्रसन्नसलिला शुभा। अगस्त्यस्याश्रमश्चैव दृश्यते कदलीभृतः दीप्तश्चैवाश्रमे इहेश सुतीक्ष्णस्य महात्मनः। दृश्यते चैव वैदेहि शरभङ्गाश्रमो महान् उपयातः सहस्राक्षो यत्र शक्रः पुरन्दरः। अस्मिन् देशे महाकायो विराधो निहतो मया एते ते तापसा देवि दृश्यन्ते तनुमध्यमे। अत्रिः कुलपतिर्यत्र सूर्यवैश्वानरोपमः अत्र सीते त्वया दृष्टा तापसी धर्मचारिणी। असौ सुतनुशैलेन्द्रश्चित्रकूटः प्रकाशते अत्र मां कैकयी पुत्रः प्रसादयितुमागतः। एषा सा यमुना रम्या दृश्यते चित्रकानना भरद्वाजाश्रमः श्रीमान् दृश्यते चैष मैथिली। इयं च दृश्यते गङ्गा पुण्या त्रिपथगा नदी नानाद्विजगणाकीर्णा सम्प्रपुष्पितकानना। शृङ्गवेरपुरं चैतत् गुहो यत्र सखा मम एषा सा दृश्यते सीते सरयूरूपमालिनी। एषा सा दृश्यते सीते राजधानी पितुर्मम अयोध्यां कुरु वै देहि प्रणामं पुनरागता। ततस्ते वानराः सर्वे राक्षसाः सबिभीषणाः उत्पत्योत्पत्त्यसंहृष्टास्तां पुरीं ददृशुस्तदा। ततस्तु तां पाण्डुरहर्म्यमालिनीं विशालकक्ष्यां गजवाजिभिर्वृताम् पुरीमपश्यन् प्लवगाः स राक्षसाः पुरीं महेन्द्रस्य यथामरावतीम्। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 23 शततमः सर्गः।